कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्कराभयदाय च अधो दृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। ॐ नमस्ते कोणसंस्थाय पिङ्गळाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दरूपाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु मे देव वरार्धोऽहमुपागतः। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु। भास्कराभयदाय च। अधो दृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसादग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कस्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। ॐ नमस्ते कोणसंस्थाय पिङ्गळाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दरूपाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु मे देव वरार्धोऽहमुपागतः। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो नीलमधुकाय नीलोत्पलनिभाय च। नमो घोराय रौद्राय भीषणाय कराळिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्कराभयदाय च। अधो दृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसादग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कस्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। ॐ नमस्ते कोणसंस्थाय पिङ्गळाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च। नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दरूपाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु मे देव वरार्धोऽहमुपागतः। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च।